जय जय श्री सीताराम, जय बालाजी महाराज। प्रिय भक्तों, आप सभी का मेरा सादर नमस्कार। प्रिय भक्तों, अगर आप बहुत दिनों से परेशान रहते हैं और बिना वजह शत्रु आपको परेशान करते हैं तो एक बार इस महाशक्तिशाली व सिद्ध मंत्र को अवश्य सुने। प्रिय भक्तों, अगर आप अपने जीवन में समस्त संकटों से मुक्ति पाना चाहते हैं और प्रभु श्री हनुमान जी महाराज की अद्भुत कृपा प्राप्त करना चाहते हैं तो आइए बिना देर के इस महाशक्तिशाली मंत्र को सुनते हैं। लेकिन उससे पहले मेरी आप सबसे एक छोटा सा निवेदन है, अगर आप इस चैनल पर नए हैं तो इस चैनल को सब्सक्राइब कर लीजिए और कमेंट में जय बजरंगबली लिखकर अपनी हाजिरी लगा दें। ओम चरितं रघुनाथस्य शतकोटि प्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। ॐ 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 चरितं रघुनाथस्य शतकोटिप्रविस्तरम्। एकैकमक्षरं पुंसां महापातकनाशनम्। ॐ चरितं रघुनाथस्य शतकोटिप्रविस्तरम् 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 एकैकमक्षरं पुंसां महापातकनाशनम्।